श्रीमद्वाग्भटविरचितम् अष्टाङ्गहृदयं सूत्रस्थानं रोगानुत्पादनीयम् अध्यायः। श्लोकः पीनसाक्षिशिरो हृद्दृङ्मन्यास्तम्भारुचिभ्रमाः सगुल्मबाष्पतस्तत्र स्वप्नो मध्यं प्रिया कथाः। समासः सगुल्म गुल्मेन संहितम् अरुचिः न विद्यते रुचिः मन्यास्तम्भः मन्यायाः स्तम्भः अक्षिशिरो हृदृक् अक्षि च शिरः च हृद् च तेषां ऋक् द्वन्द्वसमास। पीनसाक्षिशिरो हृदृङ् मन्यास्तम्भारुचिभ्रमाः पीनसः च अक्षि च शिरः च हृदृक् च मन्यास्तम्भः च अरुचिः च भ्रमः च द्वन्द्वसमास। संधिः बाष्पतः प्लस तत्र विसर्गसन्धि विसर्जनीयस्य सः स्वप्नो प्लस मध्यम विसर्गसन्धि हषि च मध्यम प्लस प्रिया अनुस्वारसन्धि मो अनुस्वारः। अन्तलिङ्गविभक्तिवचनानि पीनसः अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनम् अक्षिः इकारान्त नपुंसकलिङ्ग प्रथमा विभक्ति एकवचनम् शिरः सकारान्त नपुंसकलिङ्ग प्रथमा विभक्ति एकवचनम् हृदृक् जकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनम् मन्यास्तम्भः अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनम् अरुचिः इकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनम् भ्रमः अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनम् सगुल्मः अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनम् बाष्पतः अव्ययः तत्र अव्ययः स्वप्न अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनम् मध्यम अकारान्त नपुंसकलिङ्ग प्रथमा विभक्ति एकवचनम् प्रियाः अकारान्त स्त्रीलिङ्ग प्रथमा विभक्ति बहुवचनम् कथाः आकारान्त स्त्रीलिङ्ग प्रथमा विभक्ति बहुवचनम् पदार्थः पीनसः स्नीजिङ्ग् अक्षि ऐ शिरः हेड् हृदृक् पेन् इन् द हार्ट मन्यास्तम्भः टार्टिकोलिस् और व्रैनेक् अरुचिः टेस्ट्लेस्नेस् भ्रमः गिडिनेस् सगुल्मः ट्यूमर् लैक् मास् बाष्पतः फ्रम् टियर्स् तत्र देर् स्वप्न स्लीप् मध्यम लिक्वर् प्रिया प्लीजिङ्ग् कथाः स्टोरीस्। अन्वयः बाष्पतः पीनसाक्षिशिरो हृदृङ् मन्यास्तम्भारुचिभ्रमाः सगुल्माः भवन्ति तत्र स्वप्नं मध्यम प्रिया कथाः भिषजः भवन्ति। अर्थः suppression of बाष्पवेगा lacrimation reflex or urge to cry causes peenasa running nose akshiroga eye diseases shiroroga diseases of head hridroha cardiac ailments manyastambha neck rigidity aruchi anorexia bhrama giddiness and gulma abdominal fullness. Sleep for relaxation, intake of beverages and listening to pleasant stories are prescription in this condition. Dhanyavadaha.